ನಮಸ್ಕಾರ ನನ್ನೆಲ್ಲ ಆಧ್ಯಾತ್ಮ ಬಂಧುಗಳಿಗೆ ಶುಭ ಬುಧವಾರ ಶುಭೋದಯ. ವಿಶೇಷವಾಗಿ ಇವತ್ತು ಅಮಾವಾಸ್ಯೆ, ಶ್ರೀ ಕ್ರೋಧಿ ನಾಮ ಸಂವತ್ಸರ, ವಿಶೇಷವಾದಂಥ ಕೃಷ್ಣ ಪಕ್ಷದ ಅಮಾವಾಸ್ಯೆ. ಇಂದು ಬೆಳಗ್ಗೆ 8:51 ವರೆಗೂ ಕೂಡ ನಮಗೆ ಅಮಾವಾಸ್ಯೆ ಇರುತ್ತೆ. ತದನಂತರ ನಮಗೆ ಪಾಡ್ಯ ಪ್ರಾಪ್ತವಾಗುತ್ತೆ. ಸೌಭಾಗ್ಯ ಯೋಗದಲ್ಲಿ ಇಂದು ನಾವು ಈ ಅಮಾವಾಸ್ಯೆಯನ್ನು ಬರಮಾಡಿಕೊಳ್ತಾ ಇದ್ದೇವೆ. ವಿಶೇಷವಾಗಿ ಉದಯ ತಿಥಿಯಲ್ಲಿ ನಾವು ಅಮಾವಾಸ್ಯೆಯನ್ನು ಆಚರಣೆ ಮಾಡ್ತಾ ಇದ್ದೇವೆ. ಈ ದಿನ ವಿಶೇಷವಾಗಿ ನಮ್ಮ ಕಷ್ಟ ಕಾರ್ಪಣ್ಯಗಳನ್ನು ದೂರ ಮಾಡುವಂಥ ಒಂದು ಸ್ತೋತ್ರ ಇದು, ಹರಿಪ್ರಿಯ ಸ್ತೋತ್ರ ಅಂತ ಹೇಳಿ ಮಹಾಲಕ್ಷ್ಮಿಯ ಒಂದು ವಿಶೇಷವಾದಂಥ ಸ್ತೋತ್ರ ಇದು. ಈ ಒಂದು ಸ್ತೋತ್ರದ ಪಾರಾಯಣದಿಂದ ನಮ್ಮ ಕಷ್ಟ ಕಾರ್ಪಣ್ಯಗಳನ್ನು ನಾವು ದೂರ ಮಾಡಿಕೊಳ್ಳೋಣ ಅಂತ ಹೇಳುತ್ತಾ, ಈ ಶ್ಲೋಕವನ್ನು ನಾನು 30 ನಿಮಿಷ ಪಾರಾಯಣ ಮಾಡ್ತಾ ಇದ್ದೀನಿ. ತಾವುಗಳು ಕೂಡ ದಯಮಾಡಿ ಕೇಳಿಸ್ಕೊಳ್ಳಿ. ವಿಶೇಷವಾಗಿ ಮಹಾಲಕ್ಷ್ಮಿಯ ಅನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾಗ್ತೀರಿ. ಜೊತೆಗೆ ಡಿಸ್ಕ್ರಿಪ್ಷನಲ್ಲಿ ಶ್ಲೋಕವನ್ನು ಕೊಟ್ಟಿರ್ತೀನಿ. ತಾವು ನಮ್ಮ ಜೊತೆ ಹೇಳಬೇಕು ಅನ್ನುವಂಥವರು ಖಂಡಿತವಾಗ್ಲೂ ನನ್ನ ಜೊತೆ ಪಾರಾಯಣವನ್ನು ಮಾಡಬಹುದು. ಬನ್ನಿ, ಶ್ಲೋಕ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. त्रिलोकजननीं देवीं सुरार्चितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां। प्रत्यक्षसिद्धिदां रम्यामाद्यां चन्द्रसहोदरीं दयाशीलां महामायां भजे नित्यं हरिप्रियाम्। इन्दिरामिन्द्रपूज्यां च शरच्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां। क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीम् इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां। सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां। स्वर्णवर्णसुवस्त्रां च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्यां च भजे नित्यं हरिप्रियां। सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां। वैकुण्ठे राजमानां च सर्वशास्त्रविचक्षणां निर्गुणं निर्मलां नित्यां भजे नित्यं हरिप्रियां। धनदां भक्तचित्तस्थ सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां। शान्तरूपां विशालाक्षीं सर्वदेवनमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां। स्तोत्रमेतत्प्रभाते यः पठेद्भक्त्या युतो नरः स धनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दति। त्रिलोकजननीं देवीं सुरार्चितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां। प्रत्यक्षसिद्धिदां रम्यामाद्यां चन्द्रसहोदरीं दयाशीलां महामायां भजे नित्यं हरिप्रियाम्। इन्दिरामिन्द्रपूज्यां च शरच्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां। क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीम् इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां। सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां। स्वर्णवर्णसुवस्त्रां च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्यां च भजे नित्यं हरिप्रियां। सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां। वैकुण्ठे राजमानां च सर्वशास्त्रविचक्षणां निर्गुणं निर्मलां नित्यां भजे नित्यं हरिप्रियां। धनदां भक्तचित्तस्थ सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां। शान्तरूपां विशालाक्षीं सर्वदेवनमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां। स्तोत्रमेतत्प्रभाते यः पठेद्भक्त्या युतो नरः स धनं कीर्तिमाप्नोति। ಪ್ರಾಪ್ನೋತಿ ವಿಷ್ಣುಭಕ್ತಿಂ ಚ ವಿಂದತಿ. ತ್ರಿಲೋಕಜನನೀಂ ದೇವೀಂ ಸುರಾರ್ಚಿತಪದದ್ವಯಾಂ ಮಾತರಂ ಸರ್ವಜಂತೂನಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಪ್ರತ್ಯಕ್ಷ ಸಿದ್ಧಿದಾಂ ರಮ್ಯಾಮಾಧ್ಯಾಂ ಚಂದ್ರಸಹೋದರೀಂ ದಯಾಶೀಲಾಂ ಮಹಾಮಾಯಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಇಂದಿರಾಮಿಂದ್ರಪೂಜ್ಯಾಂ ಚ ಶರಚ್ಚಂದ್ರಸಮಾನನಾಂ ಮಂತ್ರರೂಪಾಂ ಮಹೇಶಾನೀಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಕ್ಷೀರಾಬ್ಧೀತನಯಾಂ ಪುಣ್ಯಾಂ ಸ್ವಪ್ರಕಾಶಸ್ವರೂಪಿಣೀಂ ಇಂದೀವರಾಸನಾಂ ಶುದ್ಧಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಸರ್ವತೀರ್ಥಸ್ಥಿತಾಂ ಧಾತ್ರೀಂ ಭವಬಂಧವಿಮೋಚನೀಂ ನಿತ್ಯಾನಂದಾಂ ಮಹಾವಿದ್ಯಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಸ್ವರ್ಣವರ್ಣಸುವಸ್ತ್ರಾಂ ಚ ರತ್ನಗ್ರೈವೇಯಭೂಷಣಾಂ ಧ್ಯಾನಯೋಗಾದಿಗಮ್ಯಾಂ ಚ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಸಾಮಗಾನಪ್ರಿಯಾಂ ಶ್ರೇಷ್ಠಾಂ ಸೂರ್ಯಚಂದ್ರಸುಲೋಚನಾಂ ನಾರಾಯಣೀಂ ಶ್ರಿಯಂ ಪದ್ಮಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ವೈಕುಂಠೇ ರಾಜಮಾನಾಂ ಚ ಸರ್ವಶಾಸ್ತ್ರವಿಚಕ್ಷಣಾಂ ನಿರ್ಗುಣಂ ನಿರ್ಮಲಾಂ ನಿತ್ಯಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಧನದಾಂ ಭಕ್ತಚಿತ್ತಸ್ಥ ಸರ್ವಕಾಮ್ಯಪ್ರದಾಯಿನೀಂ ಬಿಂದುನಾದಕಲಾತೀತಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಶಾಂತರೂಪಾಂ ವಿಶಾಲಾಕ್ಷೀಂ ಸರ್ವದೇವನಮಸ್ಕೃತಾಂ ಸರ್ವಾವಸ್ಥಾವಿನಿರ್ಮುಕ್ತಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಸ್ತೋತ್ರಮೇತತ್ ಪ್ರಭಾತೆ ಯಃ ಪಠೇದ್ಭಕ್ತ್ಯಾಯುತೋ ನರಃ ಸ ಧನಂ ಕೀರ್ತಿಮಾಪ್ನೋತಿ ವಿಷ್ಣುಭಕ್ತಿಂ ಚ ವಿಂದತಿ. ತ್ರಿಲೋಕಜನನೀಂ ದೇವೀಂ ಸುರಾರ್ಚಿತಪದದ್ವಯಾಂ ಮಾತರಂ ಸರ್ವಜಂತೂನಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಪ್ರತ್ಯಕ್ಷ ಸಿದ್ಧಿದಾಂ ರಮ್ಯಾಮಾಧ್ಯಾಂ ಚಂದ್ರಸಹೋದರೀಂ ದಯಾಶೀಲಾಂ ಮಹಾಮಾಯಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಇಂದಿರಾಮಿಂದ್ರಪೂಜ್ಯಾಂ ಚ ಶರಚ್ಚಂದ್ರಸಮಾನನಾಂ ಮಂತ್ರರೂಪಾಂ ಮಹೇಶಾನೀಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಕ್ಷೀರಾಬ್ಧೀತನಯಾಂ ಪುಣ್ಯಾಂ ಸ್ವಪ್ರಕಾಶಸ್ವರೂಪಿಣೀಂ ಇಂದೀವರಾಸನಾಂ ಶುದ್ಧಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಸರ್ವತೀರ್ಥಸ್ಥಿತಾಂ ಧಾತ್ರೀಂ ಭವಬಂಧವಿಮೋಚನೀಂ ನಿತ್ಯಾನಂದಾಂ ಮಹಾವಿದ್ಯಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಸ್ವರ್ಣವರ್ಣಸುವಸ್ತ್ರಾಂ ಚ ರತ್ನಗ್ರೈವೇಯಭೂಷಣಾಂ ಧ್ಯಾನಯೋಗಾದಿಗಮ್ಯಾಂ ಚ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಸಾಮಗಾನಪ್ರಿಯಾಂ ಶ್ರೇಷ್ಠಾಂ ಸೂರ್ಯಚಂದ್ರಸುಲೋಚನಾಂ ನಾರಾಯಣೀಂ ಶ್ರಿಯಂ ಪದ್ಮಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ವೈಕುಂಠೇ ರಾಜಮಾನಾಂ ಚ ಸರ್ವಶಾಸ್ತ್ರವಿಚಕ್ಷಣಾಂ ನಿರ್ಗುಣಂ ನಿರ್ಮಲಾಂ ನಿತ್ಯಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಧನದಾಂ ಭಕ್ತಚಿತ್ತಸ್ಥ ಸರ್ವಕಾಮ್ಯಪ್ರದಾಯಿನೀಂ ಬಿಂದುನಾದಕಲಾತೀತಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಶಾಂತರೂಪಾಂ ವಿಶಾಲಾಕ್ಷೀಂ ಸರ್ವದೇವನಮಸ್ಕೃತಾಂ ಸರ್ವಾವಸ್ಥಾವಿನಿರ್ಮುಕ್ತಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಸ್ತೋತ್ರಮೇತತ್ ಪ್ರಭಾತೆ ಯಃ ಪಠೇದ್ಭಕ್ತ್ಯಾಯುತೋ ನರಃ ಸ ಧನಂ ಕೀರ್ತಿಮಾಪ್ನೋತಿ ವಿಷ್ಣುಭಕ್ತಿಂ ಚ ವಿಂದತಿ. ತ್ರಿಲೋಕಜನನೀಂ ದೇವೀಂ ಸುರಾರ್ಚಿತಪದದ್ವಯಾಂ ಮಾತರಂ ಸರ್ವಜಂತೂನಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಪ್ರತ್ಯಕ್ಷ ಸಿದ್ಧಿದಾಂ ರಮ್ಯಾಮಾಧ್ಯಾಂ ಚಂದ್ರಸಹೋದರೀಂ ದಯಾಶೀಲಾಂ ಮಹಾಮಾಯಾಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಇಂದಿರಾಮಿಂದ್ರಪೂಜ್ಯಾಂ ಚ ಶರಚ್ಚಂದ್ರಸಮಾನನಾಂ ಮಂತ್ರರೂಪಾಂ ಮಹೇಶಾನೀಂ ಭಜೆ ನಿತ್ಯಂ ಹರಿಪ್ರಿಯಾಂ. ಕ್ಷೀರಾಬ್ಧೀತನಯಾಂ ಪುಣ್ಯಾಂ. धन्यां स्वप्रकाशस्वरूपिणीम् इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां स्वर्णवर्णसुवस्त्रां च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्यां च भजे नित्यं हरिप्रियां सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां वैकुण्ठे राजमानां च सर्वशास्त्रविचक्षणां निर्गुणं निर्मलां नित्यां भजे नित्यं हरिप्रियां धनदां भक्तचित्तस्थ सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां शान्तरूपां विशालाक्षीं सर्वदेवनमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां। स्तोत्रमेतत्प्रभाते यः पठेद्भक्त्या युतो नरः स धनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दति। त्रिलोकजननीं देवीं सुरार्चितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां प्रत्यक्षसिद्धिदां रम्यामाध्यां चन्द्रसहोदरीं दयाशीलां महामायां भजे नित्यं हरिप्रियाम् इन्दिरामिन्द्रपूज्यां च शरच्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीम् इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां स्वर्णवर्णसुवस्त्रां च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्यां च भजे नित्यं हरिप्रियां सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां वैकुण्ठे राजमानां च सर्वशास्त्रविचक्षणां निर्गुणं निर्मलां नित्यां भजे नित्यं हरिप्रियां धनदां भक्तचित्तस्थ सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां शान्तरूपां विशालाक्षीं सर्वदेवनमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां। स्तोत्रमेतत्प्रभाते यः पठेद्भक्त्या युतो नरः स धनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दति। त्रिलोकजननीं देवीं सुरार्चितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां प्रत्यक्षसिद्धिदां रम्यामाध्यां चन्द्रसहोदरीं दयाशीलां महामायां भजे नित्यं हरिप्रियाम् इन्दिरामिन्द्रपूज्यां च शरच्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीम् इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां स्वर्णवर्णसुवस्त्रां च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्यां च भजे नित्यं हरिप्रियां सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां वैकुण्ठे राजमानां च सर्वशास्त्रविचक्षणां निर्गुणं निर्मलां नित्यां भजे नित्यं हरिप्रियां धनदां भक्तचित्तस्थ सर्वकाम्यप्रदायिनीं। बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां शान्तरूपां विशालाक्षीं सर्वदेवनमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां। स्तोत्रमेतत् प्रभाते यः पठेद्भक्त्या युतो नरः स धनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दति। त्रिलोकजननीं देवीं सुरार्चितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां प्रत्यक्षसिद्धिदां रम्यामाध्यां चन्द्रसहोदरीं दयाशीलां महामायां भजे नित्यं हरिप्रियां इन्दिरामिन्द्रपूज्यां च शरच्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीं इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां स्वर्णवर्णसुवस्त्रां च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्यां च भजे नित्यं हरिप्रियां सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां वैकुण्ठे राजमानां च सर्वशास्त्रविचक्षणां निर्गुणं निर्मलां नित्यां भजे नित्यं हरिप्रियां धनदां भक्तचित्तस्थ सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां शान्तरूपां विशालाक्षीं सर्वदेवनमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां। स्तोत्रमेतत् प्रभाते यः पठेद्भक्त्या युतो नरः स धनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दति। त्रिलोकजननीं देवीं सुरार्चितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां प्रत्यक्षसिद्धिदां रम्यामाध्यां चन्द्रसहोदरीं दयाशीलां महामायां भजे नित्यं हरिप्रियां इन्दिरामिन्द्रपूज्यां च शरच्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीं इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां स्वर्णवर्णसुवस्त्रां च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्यां च भजे नित्यं हरिप्रियां सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां वैकुण्ठे राजमानां च सर्वशास्त्रविचक्षणां निर्गुणं निर्मलां नित्यां भजे नित्यं हरिप्रियां धनदां भक्तचित्तस्थ सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां शान्तरूपां विशालाक्षीं सर्वदेवनमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां। स्तोत्रमेतत् प्रभाते यः पठेद्भक्त्या युतो नरः स धनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दति। त्रिलोकजननीं देवीं सुरार्चितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां प्रत्यक्षसिद्धिदां रम्यामाध्यां चन्द्रसहोदरीं। दयाशीलां महामायां भजे नित्यं हरिप्रियाम्। इन्दिरामिन्द्रपूज्यां च शरच्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां। क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीम् इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां। सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां। स्वर्णवर्णसुवस्त्रां च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्यां च भजे नित्यं हरिप्रियां। सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां। वैकुण्ठे राजमानां च सर्वशास्त्रविचक्षणां निर्गुणं निर्मलां नित्यां भजे नित्यं हरिप्रियां। धनदां भक्तचित्तस्थ सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां। शान्तरूपां विशालाक्षीं सर्वदेवनमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां। स्तोत्रमेतत्प्रभाते यः पठेद्भक्त्या युतो नरः स धनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दति। त्रिलोकजननीं देवीं सुरार्चितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां। प्रत्यक्षसिद्धिदां रम्यामाध्यां चन्द्रसहोदरीं दयाशीलां महामायां भजे नित्यं हरिप्रियां। इन्दिरामिन्द्रपूज्यां च शरच्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां। क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीं इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां। सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां। स्वर्णवर्णसुवस्त्रां च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्यां च भजे नित्यं हरिप्रियां। सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां। वैकुण्ठे राजमानां च सर्वशास्त्रविचक्षणां निर्गुणं निर्मलां नित्यां भजे नित्यं हरिप्रियां। धनदां भक्तचित्तस्थ सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां। शान्तरूपां विशालाक्षीं सर्वदेवनमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां। स्तोत्रमेतत्प्रभाते यः पठेद्भक्त्या युतो नरः स धनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दति। त्रिलोकजननीं देवीं सुरार्चितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां। प्रत्यक्षसिद्धिदां रम्यामाध्यां चन्द्रसहोदरीं दयाशीलां महामायां भजे नित्यं हरिप्रियां। इन्दिरामिन्द्रपूज्यां च शरच्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां। क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीं इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां। सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां। स्वर्णवर्णसुवस्त्रां च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्यां च भजे नित्यं हरिप्रियां। सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां वैकुण्ठे राजमानां च सर्वशास्त्रविचक्षणां निर्गुणं निर्मलां नित्यां भजे नित्यं हरिप्रियां धनदां भक्तचित्तस्थ सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां शान्तरूपां विशालाक्षीं सर्वदेवनमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां। स्तोत्रमेतत् प्रभाते यः पठेद्भक्त्या युतो नरः स धनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दति। त्रिलोकजननीं देवीं सुरार्चितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां प्रत्यक्षसिद्धिदां रम्यामाध्यां चन्द्रसहोदरीं दयाशीलां महामायां भजे नित्यं हरिप्रियाम् इन्दिरामिन्द्रपूज्यां च शरच्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीम् इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां स्वर्णवर्णसुवस्त्रां च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्यां च भजे नित्यं हरिप्रियां सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां वैकुण्ठे राजमानां च सर्वशास्त्रविचक्षणां निर्गुणं निर्मलां नित्यां भजे नित्यं हरिप्रियां धनदां भक्तचित्तस्थ सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां शान्तरूपां विशालाक्षीं सर्वदेवनमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां। स्तोत्रमेतत् प्रभाते यः पठेद्भक्त्या युतो नरः स धनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दति। त्रिलोकजननीं देवीं सुरार्चितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां प्रत्यक्षसिद्धिदां रम्यामाध्यां चन्द्रसहोदरीं दयाशीलां महामायां भजे नित्यं हरिप्रियाम् इन्दिरामिन्द्रपूज्यां च शरच्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीम् इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां स्वर्णवर्णसुवस्त्रां च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्यां च भजे नित्यं हरिप्रियां सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां वैकुण्ठे राजमानां च सर्वशास्त्रविचक्षणां निर्गुणं निर्मलां नित्यां भजे नित्यं हरिप्रियां धनदां भक्तचित्तस्थ सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां शान्तरूपां विशालाक्षीं सर्वदेवनमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां। स्तोत्रमेतत् प्रभाते यः पठेद्भक्त्या युतो नरः स धनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दति। त्रिलोकजननीं देवीं सुरार्चितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां। प्रत्यक्षसिद्धिदां रम्यामाध्यां चन्द्रसहोदरीं दयाशीलां महामायां भजे नित्यं हरिप्रियाम्। इन्दिरामिन्द्रपूज्यां च शरच्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां। क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीम् इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां। सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां। स्वर्णवर्णसुवस्त्रां च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्यां च भजे नित्यं हरिप्रियां। सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां। वैकुण्ठे राजमानां च सर्वशास्त्रविचक्षणां निर्गुणं निर्मलां नित्यां भजे नित्यं हरिप्रियां। धनदां भक्तचित्तस्थ सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां। शान्तरूपां विशालाक्षीं सर्वदेवनमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां। स्तोत्रमेतत् प्रभाते यः पठेद्भक्त्या युतो नरः स धनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दति।